कालाय साक्षिणे ब्रह्मणे नमस्तुतिस्सिरपद्मषण्डमार्तण्डमूर्तये नमाम्यभोगे परिवारसम्पदं निरस्तभूतिम् अनुमार्थ विग्रहम् अनुग्रमुन्मृतित काललाञ्चनम् विना विनायकमपूर्वशङ्करम् विना विनायकमपूर्वशङ्करम् श्री गुरुभ्यो नमः हरि ओम। ओम नमो नारायणाय। अध्यास विषये प्रथम वर्णके अध्यासस्य अनेक भेदाः सन्ति, बहुविधाः अध्यासाः। तेषु अन्यतमः उपनिषदादिषु उपासना प्रकरणे नामादि उपाधिषु ब्रह्माध्यासः इति, नामादीनां ब्रह्मरूपेण ध्यानम् उपासना। अस्य आहार्य अध्यासो नाम प्रसिद्धमस्ति। तत्र संशयः उत्थापितः। सर्वत्र ब्रह्मैव सर्वव्यापी अस्ति इति, नामादिष्वपि ब्रह्मैव अस्ति, तथा चेद् कथं तत्र ब्रह्म अध्यासः करणीयः उपासनाय इति, को अत्र विशेषः इति प्रश्नः। तः अध्यासशब्दस्य यद्यपि मिथ्याध्यासे प्रसिद्धिः, तथापि अत्र विशेषरूपेण विहित अध्यासः एव अत्र भवति। मिथ्यात्वम् अत्र नास्ति, मिथ्यार्थवभासः नास्ति, कारणत्रयदोषोऽपि नास्ति विहितत्वादेव। इच्छानुसारेण अत्र कर्तव्यत्वं भाति, न तु शुक्तिकारजदादिवत् परतन्त्रमिव ज्ञानं तथा नास्ति। अतः अत्र भेदः, कश्चन भेदः अस्ति इति सूचयित्वा ज्ञानाध्यासस्य अत्र या नामादिषु ब्रह्माध्यासध्या उपासनायाश्च भेदः उक्तः। अत्र केवलं सर्वेषां परिचयार्थम् अनेकविधाः अध्यासाः भवन्ति, अध्यासभाष्यादेव ज्ञाताः अध्यासाः बहवः भवन्ति। प्रायः विंशति एकविंशत्यादि अध्यासाः अस्ति, अध्यासभेदाः भवन्ति। एतत् सर्वं पूर्वं ब्रह्मसूत्रभाष्ये विस्तरेण उक्तं, तथापि ये न ज्ञातवन्तः तेषां कृते पुनरेकवारम् अत्र ब्रूमः। लिखन्तु एतत् अनेकविध अध्यासाः। संक्षेपेण वच्मि, यतः विस्तरेण तु पूर्वमुक्तं ब्रह्मसूत्रभाष्ये, अध्यासभाष्ये विषये तत्रैव उक्तं, यदि विस्तरेण ज्ञातुमिच्छन्ति तत्रैव श्रूयतां, किन्तु संक्षेपेण अध्यासभेदाः एवं भवन्ति इति। अध्यासस्य सामान्यस्वरूपं यथा उक्तम्, अन्यत्र अन्यधर्म अवभासः, परत्र
पूर्वदृष्टावभास स्मृति रूप अयमेव भवति सामान्य लक्षण किंतु तत्र अध्यास भाष्यम अधिकृत्य यथा विचारयामः तत्रैव बहुविधाः अध्यासाः उक्ताः दृश्यन्ते। एकैकं संक्षेपेण उदाहरणसहितं वदिष्यामि। प्रथमः अर्थाध्यासः। अर्थाध्यासो नाम प्रथमः। तत्र तस्य अयं स्वरूपः यद् नास्ति तद्रूपेण अवभासः। यद् यद् वस्तु नास्ति तद्रूपेण अवभासः अर्थाध्यासः इत्युच्यते। यथा शुक्तिकायां रजतं नाम पदार्थः नास्ति किन्तु तत्र रजतरूपेण अवभासः अर्थाध्यासः इति प्रथमः। एवमेव अध्यासभाष्यात् युष्मदस्मत् प्रत्ययगोचरयोः इत्यत्र इतरेतर भाव अनुभवत्तो सिद्धायां तद्धर्माणामपि सुतराम् इतरेतर भाव अनुभवत्तिरित्यर्थः। अतः यद् नास्ति शुक्तिकायां रजतं नास्ति तत्र रजताध्यासः अर्थाध्यासः इत्युच्यते। लक्षणं तु एतदेव यद् नास्ति तद्रूपेण दर्शनं भासनम् अध्यासः। अनन्तरं द्वितीयाध्यासः प्रसिद्धः ज्ञानाध्यासः इति। ज्ञानाध्यासः तत्रैव शुक्तौ रजतमिति ज्ञानं। पूर्वं तु अर्थरूपेण अत्र तु ज्ञानरूपेण तादृशः विचारः आगतः। शुक्तौ रजतमिति ज्ञानम् अर्थरूपेण ज्ञानरूपेणैव भेदः। स्वरूपस्तु तथैव यद् नास्ति तस्य तद्रूपेण ज्ञानम्। यत् नास्ति तस्य तत्र तद्रूपेण ज्ञानं ज्ञानाध्यासः इत्युच्यते। यथा भाष्ये अस्मत्प्रत्ययगोचरे युष्मत्प्रत्यय अध्यासः युष्मत्प्रत्ययज्ञानम् अस्मत्प्रत्ययगोचरे विषयिणिचिदात्मके युष्मत्प्रत्ययगोचरविषयाणां ज्ञानं यद्भवति तद् ज्ञानाध्यासः इत्युच्यते। अस्य अत्र ज्ञानस्य प्राधान्यम्। अनन्तरं तृतीयः यावत् प्रत्यगध्यासः। प्रत्यगध्यासः प्रत्यक्शब्दस्य अर्थः अन्तः इति। प्रत्यगध्यासः प्रत्यगात्मनि अहङ्काराध्यासस्य नाम प्रत्यगध्यासः इति। प्रत्यगात्मनि अस्मत्प्रत्ययगोचरे विषयिणि चिदात्मके प्रत्यगात्मनि अहङ्कारस्य अध्यासः अहंकर्तृत्वस्य अध्यासः सः प्रत्यगध्यासः इत्युच्यते। एतत् सर्वम् अध्यासभाषे एव अस्ति उदाहरणभेदेन। अत्यन्तसूक्ष्मत्वात् प्रत्यगात्मनि अध्यासः अहङ्कारस्य प्रत्यगात्मनि विशेषेण अध्यासः। यद्यपि युष्मत्प्रत्ययगोचराणां सर्वेषामेव अध्यासः अस्ति तथापि अहङ्काराध्यासस्य विशेषः। अहंकार अध्यासेनैव आध्यात्मिक अध्यासाः अन्य अध्यासाः प्रवर्तन्ते। चतुर्थः पराग अध्यासः इति। पराग अध्यासः पराग इति परत्र। प्रत्यगात्मनः भिन्नवस्तुनि बहिर्वस्तुनि अध्यासः। तस्य पूर्वविपरीतलक्षणं भवेत्। प्रत्यगात्मनः अन्तःकरणेषु पुत्रमित्रादिषु च अध्यासः।
प्रत्यगात्मनः अहमः अंधकरणेषु तत्कार्येषु बुद्ध्यादिषु सर्वत्र तथा पुत्रमित्रादिषु पुत्रभार्यादिषु च अध्यासः पुत्रभार्यादयः बहिष्ठाः सन्ति एवम् अंधकरणस्य वृत्तयः आत्मनो बहिष्ठाः आत्मनः पृथक् भूताः तेषु अध्यासः अस्य नाम परागध्यासः इति तत्रैव भाष्ये विषये अध्यासः यथा तद्यथा पुत्रभार्यादिषु विकलेषु सकलेषु अहमेव विकलः सकलः इति तत्र उदाहरणं भाष्यादेव तद्यथा पुत्रभार्यादिषु विकलेषु सकलेषु वा पुत्रभार्यादिषु विकलेषु तेषु रोगादिषु रोगादिना विकलेषु अथवा सुखादि अनुभवेन सकलेषु एक पूर्ण पूर्णतया भवेत् चेत् तत्र अहमित्यभिमानः पुत्रः जातः इति अहमेव जातः इति मन्यते इति अहमः अस्मत् प्रत्यगात्मनः अन्तःकरणादिषु आरभ्य पुत्रादिषु सर्वत्र अध्यासः अयं परागध्यासः उच्यते अन्तःकरणस्य सूक्ष्मभेदेन उच्यते अनन्तरं पञ्चमः यावत् स्वरूप अध्यासः अथवा तादात्म्य अध्यासः इति स्वरूप अध्यासः अथवा कदाचित् तादात्म्य अध्यासः इत्यपि वदन्ति तत्र किं कथं भवति अहमितं मम इतमिति इत्यपि भाष्ये अस्ति इदं गृहम् इदं पुस्तकम् अहम् इदं मम इदं मम इदमिति अन्यदस्ति इदानीं केवलम् अहमितमिति अध्यासः शरीरोऽस्मि स्थूलोऽस्मि कृष्णोऽस्मि शुक्लोऽस्मि इत्यादि अध्यासः स्वरूप अध्यासः तत्रैव भवति मनादिषु सर्वत्र एवमेव चिन्तयामि इत्युक्ते तत्र क्रियाध्यासः अन्यः भवति क्रियारूपेण किन्तु अहमस्मि इति एतावत् मात्रं स्वरूपाध्यासः भवति तादात्म्य अध्यासः अन्यस्य अन्यसम्बन्धेन अहमस्मि अहमितं स्थूलोऽहम् इत्यादिभावेन अहमः तद्विषयसम्बन्धेन स्वरूपाध्यासः इति पञ्चमः भवति अनन्तरं षष्ठाध्यासः संसर्ग अध्यासः अथवा सम्बन्ध अध्यासः इत्युच्यते अनन्तरपदमेव स्वरूपाध्यासस्य यथा भवति तथैव किन्तु अत्र मम इदम् इति सम्बन्धेन अध्यासः संसर्गेण यस्य संसर्गः जातः तेन अध्यासः भवति मम इदम् अतः अस्य अध्यासस्य नाम संसर्गाध्यासः अथवा सम्बन्धाध्यासः मम इदमिति मम इदमिति अहमिदं मम इदमिति भाष्ये एव अस्ति एष अध्यासस्तु धर्म अध्यासे अन्तर्भवति धर्माध्यासो नाम अनन्तरं भवति तत्रैव अन्तर्भूतः विशेषाध्यासः संसर्गाध्यासः इत्युच्यते अनन्तरं धर्माध्यासः धर्मः इति शब्दस्य अर्थः गुणाः विशेषणाः इत्यर्थः विशेषणानि यानि सन्ति तस्यैव धर्म इति नाम तु विशेषण अध्यासः विशेषणविशिष्टः इति धर्माध्यास्य अध्यासस्य नाम गुणाध्यासः इत्यपि भवति अथवा विशिष्ट अध्यासः इत्यपि भवति यथा कृशोऽहं स्थूलोऽहम् इत्यादि शरीरधर्मस्य कृशभावस्य स्वात्मनि कृशोऽहमिति अध्यासः स्थूलीभावस्य स्थूलोऽहमिति अध्यासः पृथुत्वं स्वात्मनि अध्यस्यति अतः शरीरधर्मः एषः ये जातः
एष शरीरधर्म जन्म शरीरधर्म तस्यापि अहम अहम मम एव जन्म इति मन्यते अहमेव जातः इति अहमेव वर्धे इति मन्यते यद्यपि वर्धनम वृद्धि शरीरस्य भवति तदापि अहमेव वर्धे इति चिन्तयति एवं अहमेव मरिष्यामि इति चिन्तयति शरीरस्य मरणं भवति तदापि धर्माध्यासेन शरीरधर्मान् आत्मनि अध्यस्यति इदे रोगः रोगाः भवन्ति चेत् तदनुसारेण रोग्यहं रुग्णोहं रोगेण रुग्णोहमिति मन्यते धर्माध्यासेन तदा भवति तत्र यत्र यस्य कस्यापि धर्मस्य अध्यासः स्वात्मनि कृत्वा अहं तदेव अस्मि इति मन्यते धर्माध्यासः धर्माध्यासस्य अन्तर्गत अध्यासः क्रियाध्यासः इति भवति क्रियाध्यासः यथा गुणानाम् अध्यासः कृशोऽहं स्थूलोऽहम् इत्यादि तथैव तिष्ठामि गच्छामि ब्रवीमि इत्यादि क्रिया अधिकृत्य क्रिया अनुसारेण अध्यासः क्रियाध्यासः तिष्ठामि इत्यादि रूपेण क्रियाध्यासः एतत् सर्वं भाष्ये एव अस्ति तिष्ठामि गच्छामि इत्यादि सर्वं धर्माध्यासानन्तरं क्रियाध्यासोऽपि भवति एतदपि गणयितुं शक्यते अनन्तरं धर्म्य अध्यासः भवति धर्माध्यासानन्तरं धर्म्य अध्यासः तद् अन्योन्यस्मिन् अन्योन्यात्मगताम् इत्युक्तं भाष्ये अहं प्रत्ययिनम् अशेषस्वप्रचारसाक्षिणि प्रत्यगात्मानं सर्वसाक्षिणम् अन्तःकरणादिषु अध्यस्यते अत्र धर्मी प्रत्यगात्मा अस्ति अहं प्रत्ययी अस्ति अहं प्रत्ययिनम् आत्मानं अन्यस्मिन् अध्यस्यति अहं प्रत्ययिनम् आत्मानम् अशेषस्वप्रचारसाक्षिणि अशेषमनप्रचारसाक्षिणि प्रत्यगात्मनि प्रत्यगात्मानं सर्वसाक्षिणम् अन्तःकरणादिषु अध्यस्यति यथा शरीरधर्माणाम् अध्यासः आत्मनि तथैव आत्मनः अध्यासः शरीरादिषु अन्तःकरणादिषु अन्तःकरणादहङ्कारादारभ्य सर्वत्र प्रत्यगात्मनः सर्वसाक्षिणः अध्यासः अस्यैव नाम धर्म्य अध्यासः इति सर्वेषाम् अध्यासानां परस्परं कश्चन सूक्ष्मः भेदः वर्तते तद् ध्यातव्यं भवति तदेव पृथक्ता ज्ञातुं शक्यते कस्य कस्मिन् अध्यासः भवति इति विशेषः अत्र धर्मिणः धर्मे अध्यासः अथवा धर्मिणः अन्तःकरणादिषु अध्यासः धर्मस्य धर्मिणि अध्यासः धर्माध्यासः इति पूर्व कृशोऽहमिति अनन्तरम् अन्यः अध्यासः संस्कार अध्यासः इति संस्कार अध्यासः संस्काररूपेण स्मृतिरूपेण यद्वर्तते तद् स्मृत्वा अन्यस्मिन् दृश्यमाने पदार्थे अध्यस्यति यथा प्रसिद्ध उदाहरणे स्मृतिरूपः परत्र पूर्वदृष्टावभासः इत्युक्तं भाष्ये तस्यैव उदाहरणं भवति शुक्तिकादिषु शुक्तिकायां रजताध्यासः इदानीं रजतस्य संस्कारसम्बन्धेन संस्कारसम्बन्धः एव अस्ति स्मृतिरूपत्वमस्ति तस्य प्रत्यक्षदृश्यमानशुक्तिकायाम् अध्यासः तदा संस्कारस्य स्मरणस्यैव अध्यासः भवति स्मृतेरेव अध्यासः भवति स्मर्यमाणविषयस्य इत्यर्थः स्मर्यमाणविषयस्य अन्यत्र अध्यासः अत्र तु अहमः सम्बन्धः नास्ति अन्यधर्माणां सम्बन्धः नास्ति स्मृतौ यदस्ति तद् निरन्तरं स्मरन् अन्यत्र अध्यस्यति तादृशं वस्तु दृष्ट्वा तत्र अध्यस्यति अतः स्मरणपथि एव तत्सर्वमस्ति अन्यत्र नास्ति
तद विषये चिंतनमपि न करोति एवमेव स्वप्नादिषु एव एवं भवति तदा निरन्तरं स्मर्यते चेत् तादृशः एव सम्पद्यते अहं रुग्णः अहं रुग्णः इति निरन्तरं स्मर्यते स साक्षात् रुग्णः भवति रोगी भवति एवमेव अहं सिद्धः इति स्मर्यते निरन्तरं तथा तसिद्धो भवति बलवान् इति स्मर्यते बलवत्त्वं तस्य सम्पद्यते शुद्धोऽहम् इति स्मर्यते तदेव भवति ब्रह्मास्मि इति स्मर्यते तदेव भवति एतत् सर्वं संस्कार अध्यासरूपेण भवति एतत् स्वयमपि कर्तुं शक्यते यद्यपि संस्कार अध्यासः विषयेषु भवति अतः अस्य नाम कृतम् अस्ति भाष्ये नैसर्गिकोऽयमध्यासः एवम् अयम् अनादिरनन्दो नैसर्गिकोऽयमध्यासः ये नैसर्गिकशब्देन पूर्व अनुभूत संस्कार वशाद् उद्भूतः अध्यासः इत्यर्थः निसर्गतः एव जातः निसर्गतः किं जायते पूर्व अनुभव अनुसारेण सर्वे प्रत्ययाः जायन्ते अतः पूर्वकृत संस्कार अनुसारेण नैसर्गिको अध्यासः एवं विवेचनं कर्तव्यं तथा यदा एवं विवेचनं क्रियते चेत् अध्यासभाष्यस्य स्पष्टं ज्ञानं भवति तत्र भेदः कथं ज्ञायते इति अनन्तरम् अन्येपि अध्यासाः सन्ति प्रसिद्धाः सोपाधिक अध्यासः एतद् विषये पूर्वमुक्तं शास्त्रेषु अयं शब्दः प्रयुक्तः पारिभाषिकशब्दः सोपाधिक अध्यास इति तथा सोपाधिक अध्यासानन्तरं निरुपाधिकं भवति सोपाधिक अध्यासस्य लक्षणं पश्यन्तु अयं विशेषः विशिष्ट अध्यासः उपाधि अपगममादाय उपाधि अपगमात् अस्य अपगमः यावद् उपाधि भवति तावद् दृश्यते अतः सोपाधिकः इति उपाधिनाशे एव तस्य नाशः केवलं ज्ञानेन नाशः न उपाधिनाशे नाशः भवति उपाधि अपगमात् अस्य अपगमः अस्य अध्यासस्य अपगमः तु उपाधि अपगमात् यस्य अपगमः भवति तादृश अध्यासानां नाम सोपाधिक अध्यासः इति अयमेव भेदः यथा जीवेश्वरादिभेदाः जीवेश्वरादिभेदाः जीवोपाधिः मनुष्यशरीरत्वादिजीवोपाधिः अविद्या जीवोपाधिः एवम् ईश्वरोपाधि मायोपाधि तो उपाधिभेद उपाधिनाशे एव अस्य नाशः नो चेत् केवलं ज्ञानेन न भवति स्मरणेन अपि न भवति यावदुपाधि दृश्यते यावदुपाधि वर्तते तावत् नाशः नास्ति यथा जले सूर्यप्रतिबिम्बदर्शनं जले सूर्यप्रतिबिम्बं दृष्ट्वा स प्रतिबिम्बरु प्रतिबिम्बः एव वास्तविका बिम्बः नास्ति इति जानीमः निश्चिनुमः किन्तु तथापि यावत्कालं तत्र उपाधिरस्ति जलोपाधिरस्ति तावत्कालं प्रतिबिम्बस्य दर्शनं भवत्येव तस्य निवारणं न भवति एवमेव मरुमरीचिकातौ अपि ज्ञानानन्तरमपि तथैव दृश्यत कुतः उपाधे नाशाभावात् एवमेव अयमेव अत्र विशेषः सर्वे पृच्छन्ति रज्जुज्ञानानन्तरं सर्पस्य निवृत्तिर्भवति तथा वेदान्तादिभ्यः ब्रह्मज्ञानानन्तरम् अस्य जगतः शरीरस्य निवृत्ति कुतो न जायते इति यदि आध्यासिकः कल्पितः स्यात् तथा जायेत कुतो न जायते इति पृच्छन्ति जनाः अत्र इदमेव कारणं
सोपाधिकाध्यासे यावत् उपाधिस्तिष्ठते तावत् अध्यास प्रक्रिया प्रातिभासिक रूपेण प्रचलति एव। प्रातिभासिकत्वं तु ज्ञायते, प्रातिभासिकत्वं व्यावहारिकत्वं पारमार्थिकत्वं एतत् सर्वं ज्ञानेन भवति, किन्तु तत्र निवृत्तिर्नाम क्रिया सा तु उपाधिनाशादेव भवति, ततः पूर्वं न भवति। अतएव जीवन्मुक्ता अपि शरीरस्थाः प्रारब्धशेषम् अनुभूयैव शरीरत्यागं कुर्वन्ति, तावत्कालं शरीरयात्रा तथैव चलति, भोजनविहारातयः पूर्ववतेव अनुवर्तन्ते, तत्र भेदः न भवेत्। तस्य कारणं सोपाधिक अध्यास, अध्यासनिवृत्ते अपि सोपाधिकत्वात् उपाधिपर्यन्तं तसृष्टति, अयं विशेषः। अतः यथा भाष्ये तत्रैव अस्ति, एकश्चन्द्रः सद्वितीयवत् इति, एकश्चन्द्रः सद्वितीयवत्, एकः एव चन्द्रः अस्ति इति सम्यक् जानीमः, अस्माकं निश्चयज्ञानं सुतरां जानीमः, एकः एव चन्द्रः अस्ति, एकः एव सूर्यः अस्ति। किन्तु तिमिररोगविशेषात् एकश्चन्द्रस्य द्विधा दर्शनं भवति, सद्वितीयः चन्द्रः भवति। इदानीं यावत्कालं रोगः तिष्ठति, तिमिररोगस्तिष्ठति, तावत्कालं जानन्नपि, एकचन्द्रस्य सत्यत्वं जानन्नपि द्विचन्द्रं पश्यति, चन्द्रद्वयं पश्यति। कारणं तत्र किं? तत् उपाधिरस्ति इत्येव, तावदेव कारणम्। अत एवमेव वर्ण उपनेत्रान् धारयन्ति, वर्ण उपनेत्रमिति ग्लास् अस्ति, यदा कृष्णवर्णः हरितवर्णः इत्यादिकं, उपनेत्रं धारयित्वा उपनेत्रस्य यः वर्णः नीलपिदातयः, स एव वर्णः, स एव तमेव वर्णम् अग्रे पश्यति, तद् विषयं तमेव वर्णरूपेण पश्यति। यथा उपनेत्रम् अपसारयति निवारयति, तथा तस्य नाशः तथैव भवति, अन्यथा तथा वर्णस्य नाशः न भवति उपाधित्वात्। एवमेव सोपाधिक अध्यासः, महान् अध्यासः यावत्कालं उपाधिरस्ति तावत्कालं स अध्यासः तथैव तिष्ठति, ज्ञानानन्तरमपि भेदः न सिद्ध्यति, तथैव दर्शनं भवति। अस्य विपरीतः निरुपाधिक अध्यासः इति अन्यः अध्यासः, सोपाधिक अध्यासः, निरुपाधिक अध्यासः। निरुपाधिक अध्यासः यथा शुक्तिका रजतादौ यदा भवति, निरुपाधिक अस्य लक्षणम् एवं भवति, आत्मनि अहङ्कार अध्यासः, आत्मनि अहङ्कार अध्यासः निरुपाधिक अध्यासः। अस्य अधिष्ठानज्ञानादेव निवृत्तिः, न तु उपाधि अभावात्, उपाधि अभावात् निवृत्तिर्न, अधिष्ठानज्ञानं यथा भवति, अधिष्ठानज्ञानं यदा भवति, यस्मिन् काले भवति, तदा एव तस्य निवृत्तिः, न तु ततः पूर्वं परोक्षज्ञानेन वा अन्येन वा तस्य नाशः नास्ति। अधिष्ठानज्ञानादेव निवृत्तिः अस्य निरुपाधिक अध्यासस्य। अधिष्ठानज्ञानं यदा भवति सकृतेव तस्य निवृत्तिर्भवति। शुक्तिका हि रजतवदभवासदे इति तत्रैव उदाहरणमस्ति अध्यासभाषे, एकश्चन्द्रः द्वितीय सद्वितीयवत् शुक्तिकादिः रजतवदभवासदे, द्वयमपि तत्रैव दत्तं भाष्ये। अत्र सोपाधिक अध्यासस्य निरुपाधिक अध्यासस्य उदाहरणं भवति। शुक्तिका रजतवत्, शुक्तिका ज्ञाने यदा शुक्तिका अधिष्ठानज्ञानं भवति तदैव रजतनिवृत्तिः, यावदुपाधिस् न तिष्ठति, उपाधिस्तु अस्ति वा न वा अत्र प्रश्नः नास्ति,
अधिष्ठान ज्ञानादेव अस्य निवृत्तिर्भवति। एवमेव प्रत्यगात्मनः साक्षिणः स्वरूपज्ञानात् नेति नेति प्रक्रियया अथवा दृष्टदृश्य प्रक्रियया वा पंचकोश प्रक्रियया वा स्वरूपज्ञानात् साक्षिणः स्वरूपज्ञानात् एको देवः सर्वभूतेषु गूढः सर्वव्यापी सर्वभूतांतरात्मा कर्माध्यक्षः सर्वभूतादिवासः साक्षी चेता केवलो निर्गुणस्य अहम् मम चैतन्यस्वरूपं साक्षिणः एव अतः निर्विशेष साक्षी अस्मि इति यथा अधिष्ठानस्य अनुभवः जायते तथा सर्वोयं प्रपञ्चः आध्यासिक परिकल्पितः निरुपाधिकः सर्वोयं प्रपञ्चः नश्यति सोपाधिकस्तु न नश्यति सोपाधिकस्तु मायाकृत प्रपञ्चस्तु तथैव तिष्ठति यावत्कालं शरीरादिकं सर्वं तथैव तिष्ठति किन्तु निरुपाधिक प्रपञ्चः अहं मम इत्यादि व्यवहारः अहं मनुष्यः इत्यादि व्यवहारः यः भवति सामान्य व्यवहारः अहंकार अध्यासः भवति तत्सर्वं निवर्तते पुण्यपापे निवर्तेते सर्वं निवर्तते कुतः साक्षिणः स्वरूपज्ञानात् निरुपाधिक स्वरूपज्ञानात् उपाधेय सम्बन्धः तत्र नास्ति कल्पित उपाधि यदि अस्ति तथा तु कल्पित उपाधेः तदेव निवर्तिर्भवति कल्पित उपाधिस्तु यथा तावत्कालमेव तिष्ठति यदा कश्चन नाटकातौ अभिनयं कुर्वन् नटः स्वयं रामः कृष्णः रावणः इत्यादि मन्यते तत्तु कल्पित उपाधिरस्ति वास्तविकरूपेण स रावणः नास्ति न रामः अस्ति अतः एव कल्पित उपाधिश्चेत् तथैव निवर्तते किञ्चित् कालानन्तरं किन्तु निरुपाधिकस्य तु अधिष्ठानज्ञानेन निवृत्तिः न तत्तदपूर्वम् अतः भाष्येऽपि उक्तम् एतत्सर्वं नेतिना नेति प्रक्रियया ज्ञातव्यं निरुपाधिकस्वरूपं तु नेति नेति प्रक्रियया एव ज्ञायते आत्मनः स्वरूपं किन्तु यदा ब्रह्मज्ञानं भवति तदैव एतत्सर्वं सत्यं नास्ति तत् सर्वं मिथ्या इति प्रपञ्चो नाम कश्चन नास्ति कश्चन पदार्थः नास्ति प्रपञ्चो नाम नास्ति एव इति ज्ञानं भवति अनावेदिते तु ब्रह्मणि ब्रह्मज्ञानं कुरु प्रपञ्च प्रविलयनं च इति शतकृत्वा उक्तोऽपि न प्रपञ्च प्रविलयो ब्रह्मज्ञानं वा जायेत इत्यादि भाष्ये अस्ति अतः अधिष्ठानस्य ज्ञानात् एव अस्य निवृत्तिः अनावेदिते ब्रह्मणि ब्रह्मणः ज्ञानं विना एतद् ब्रह्मसूत्रभाष्ये अस्ति प्रपञ्चप्रविलयं गुरु पुनः पुनः वेदान्ते गुरवः वदन्ति प्रपञ्चप्रविलयं गुरु प्रपञ्चप्रविलयं गुरु प्रपञ्चो नाम नास्ति प्रपञ्चो नाम मिथ्या अस्ति इत्यादि वचनं शतकृत्वा श्रुत्वापि शतवारम् अधिकं श्रुत्वापि न प्रपञ्चप्रविलयो जायते श्रुत्वा श्रुत्वा पुनः पुनः श्रावं श्रावं मनसि विक्षोभः जायते किन्तु प्रपञ्चप्रविलयः नास्ति अथवा निद्रा आयाति श्रुतमेव पुनः श्रूयते चेत् तत्र इच्छा न भवेत् श्रोतुः शुश्रूषा न भवेत् अतः किं नूतनं किमपि श्रोतव्यं यदत् पूर्वोक्तमेव पुनः पुनरुच्यते इति मनसि ग्लानिः भवति मनः न प्रवर्तते तदेव श्रावं श्रावमपि पुनः पुनः तदवस्था एव भवति तत्र व्यत्यासः परिवर्तनं न जायते कुतः तत्र अनावेदिते तु ब्रह्मणि ब्रह्मणः साक्षिणः अधिष्ठानस्य ज्ञानं न अभवत् इत्यतः अनावेदिते तु ब्रह्मणि ब्रह्मज्ञानं गुरु
ब्रह्मज्ञानम गुरु ब्रह्मज्ञानम गुरु इति साधक कृत्वा उक्त्वापि ब्रह्मज्ञानम न जायते पुनः पुनरुक्त्वा सर्वं विस्मरति अतएव यदत् सर्वं ज्ञान विषये चिंतनं शास्त्राध्ययनं पुनरावृत्तिः यदत् सर्वं युवा अवस्थायामेव क्रियते चेत् सम्यक् भवेत् बाल्यकालादारभ्य क्रियते चेत् अतीव शोभनं कुतः तदेव बुद्धेः विकासः भवति यदत् सर्वं बुद्धौ स्थापितं भवेत् अन्यथा केवलं किञ्चित् कालं श्रुत्वा तदेव स्मृत्वा तदेव विस्मरति तथा भवेत् अतः तत्रैव भाष्यकारैरुक्तं यावत् ब्रह्मज्ञानं न भवति तावद् न विश्रामः निरन्तरप्रयत्नः आवश्यकः अतः ब्रह्मज्ञानं कुरु इत्यादि व्यवहारः तथैव सार्थकः भवेत् तस्यैव नाम निरुपाधिक अध्यासः इति सोपाधिक अध्यासः निरुपाधिक अध्यासः अनन्तरं भवति केवलसम्बन्ध अध्यासः केवलसम्बन्ध अध्यासः इति केवलसम्बन्ध अध्यासः इति कथं केवलं सम्बन्धस्यैव अध्यासः वास्तविकसम्बन्धः नास्ति सम्बन्धः कस्यापि नास्ति तथापि सम्बन्धः अस्ति इति अध्यस्य मनसि धार्य तथैव भवति मनसि मन संवेषणं कृत्वा सम्बन्धभावेऽपि सम्बन्धं विचार्य भवति एव केवलसम्बन्ध अध्यासः यदा अनात्मनि आत्माध्यासे न आत्मनः स्वरूपाध्यासः यथा एकत्र दृष्टान्तं पश्यन्तु अनात्मनि एकत्र आत्माध्यासः क्रियते किन्तु आत्माध्यासेऽपि तत्र स्वरूप अध्यासः नास्ति यथा विवाहकाले कन्याया सह वरस्य वैवाहिकसम्बन्धः क्रियते वैवाहिकसम्बन्धः तत् कल्पितः एव विवाहनिमित्तेन विवाहनिमित्तकर्मे कर्मणा संस्कारेण अन्यत् अन्यत्र जाता कन्या अन्यत्र जातं वरं वृणुते तथा तत्र सम्बन्धः जायते वरेणापि कन्यायां सम्बन्धः कल्पितः सम्बन्धकल्पितः केवलसम्बन्धः कल्पितः कन्यापि वरजनेषु सम्बन्धः तस्यापि कल्पितः एवं कल्पितः सम्बन्धः तु पुत्रभार्यादिषु विकलेषु अहमेव विकलः इत्यादि कल्प्यते अहमेव विकलः अहमेव सकलः इति कल्पना अस्ति किन्तु तत्र भेदः कथ इत्युक्ते तत् पूर्वोक्तः एव पुत्रभार्यादिषु सकलेषु अहमेव विकलः इत्यादि अनात्मनि आत्माध्यासः इति तत्र उक्तं पूर्वमेव उदाहरणमुक्तम् अन्तःकरणादिषु परागध्यासः प्रत्येकाध्यासस्य परागध्यासस्य विषये तत्रापि उक्तं यदा धर्माध्यासे अपि भवति धर्माध्यासे तु तथा न परागध्यासे भवति एतत् सर्वं किन्तु अत्र अयं विशेषः सम्बन्धाध्यासस्य परागध्यासस्य च अयं विशेषः परागध्यासे विषये तद् यदा पुत्रभार्यादिषु विकलेषु सकलेषु अहमेव विकलः सकलः इति अध्यस्यते किन्तु कदापि अहमेव पुत्रभार्यादिरिति न अभिमन्यते पुत्रभार्यादीनां सम्बन्धः अस्ति किन्तु अहमेव पुत्रः अहमेव भार्या यदि कश्चन पृच्छति भवतः दाराः कुत्र सन्ति अहमेव अस्मि दाराः इति न वदति सः दाराः अन्यत्र सन्ति इत्येव वदति अतः तत्र सम्बन्धमात्रस्य अध्यासः भवति स्वरूप अध्यासः न स्वरूप अध्यासस्य भेदः न यदा स्वयमेव भुक्त्वा भार्यादयः भुक्ताः इति न चिन्त्यते तेषां भोजनं पृथक् करणीयमेव अहं भुक्तः भोजनं कृतवान् अन्येषां भोजनं न अभवत् इति पृथक्तया चिन्तयति अतः तत्र स्वरूप अध्यासः नास्ति
ಕೇವಲ ಸಂಬಂಧ ಅಧ್ಯಾಸ, ಕೇವಲ ಸಂಬಂಧ ಅಧ್ಯಾಸ. ಸೋಪಿ ಅಧ್ಯಾಸ ನೈಮಿತ್ತಿಕ ಇತ್ಯುಚ್ಯತೆ. ಕೇವಲ ಸಂಬಂಧ ಅಧ್ಯಾಸ ನೈಮಿತ್ತಿಕ ಭವತಿ, ಅಧ್ಯಾಸಸ್ತು ಅಸ್ತಿ. ಭಾರ್ಯಾದಿಷು ಸಕಲೇಷು ವಿಕಲೇಷು ಅಹಮೇವ ವಿಕಲ ಇತ್ಯಾದಿ ಮನ್ಯತೆ. ಕಿಂತು ಸೋಪಿ ಸಂಬಂಧ ನೈಮಿತ್ತಿಕ, ಕೇನ ನಿಮಿತ್ತೇನ? ವೈವಾಹಿಕ ನಿಮಿತ್ತೇನ, ವಿವಾಹ ಕರ್ಮ ನಿಮಿತ್ತೇನ ಅತ್ರ ಸಂಬಂಧ ಜಾತಃ. ತದಪೂರ್ವಂ ತಸ್ಯ ಕನ್ಯಾಯಾಃ ಅಸ್ಯ ಚ ಸಂಬಂಧ ಪೂರ್ವಂ ನ ಆಸೀತ್. ಅಯಂ ಸಂಬಂಧ ವೈವಾಹಿಕ ನೈಮಿತ್ತಿಕ ಸಂಬಂಧ, ಅಯಮೇವ ಕೇವಲ ಸಂಬಂಧಾಧ್ಯಾಸ ಇದು ಅಸ್ತಿ. ಅತಃ ವೈವಾಹಿಕ ನಿಮಿತ್ತ ವೈವಾಹಿಕ ವಿಚ್ಛೇದ ಭವತಿ ಚೇತ್ ಸಂಬಂಧೋಪಿ ನಿವರ್ತತೆ, ತತಃ ಪರಂ ಸಂಬಂಧ ನಾಸ್ತಿ. ಯತ್ರ ತಾದೃಶ ಸಂಬಂಧ ಭವತಿ. ಅಥವಾ ಸ್ನೇಹೇನ ಸಂಬಂಧ, ಶತ್ರುತಯ ಸಂಬಂಧ ಇತ್ಯಾದಿಕಂ ಸರ್ವಂ ಭವತಿ, ನೈಮಿತ್ತಿಕ ಸಂಬಂಧ. ಏವಂ ಕೇವಲ ಸಂಬಂಧ ಅಧ್ಯಾಸ. ಅನಂತರಮಸ್ತಿ ಸಂಬಂಧೇನ ಸಂಬಂಧಿನಃ ಅಧ್ಯಾಸ. ಸಂಬಂಧೇನ ಸಂಬಂಧಿನಃ ಅಧ್ಯಾಸ, ಸಂಬಂಧೇನ ಮಾಧ್ಯಮೇನ ಸಂಬಂಧಿನಃ ಸ್ವಸ್ಯ ಚ ಅಧ್ಯಾಸ. ಕಥಂ ಭವತಿ? ಆತ್ಮನಿ ದೇಹಾದಿ ಅನಾತ್ಮ ಸಂಬಂಧ ಸ್ವರೂಪಶ್ಚ ಅಧ್ಯಸ್ಯತೆ. ಆತ್ಮನಿ ಪ್ರತ್ಯಗಾತ್ಮನಿ ಜೀವಾತ್ಮನಿ ದೇಹಾದಿ ಅನಾತ್ಮ ಸಂಬಂಧ ಪ್ರಥಮ ಅಧ್ಯಸ್ಥ. ದೇಹಾದೀನಾಂ ಅನಾತ್ಮನಾಂ ಸಂಬಂಧ ಅಧ್ಯಸ್ಥ. ಮಮ ಅಯಂ ದೇಹ, ದೇಹೋ ಅಯಂ ಮಮ ಇತಿ ಆತ್ಮನಿ ದೇಹಾದಿನಾ ದೇಹಾದಿ ಸಂಬಂಧ ಅಧ್ಯಾಸ, ದೇಹಾದಿ ಅನಾತ್ಮನಾಂ ಸಂಬಂಧ ಅಧ್ಯಸ್ಥ. ಅನಂತರಂ ತದಧ್ಯಾಸ ಅನಂತರಂ ಸ್ವರೂಪಚ್ಚ ಅಧ್ಯಸ್ಯ. ದೇಹಸ್ಯ ಮಮ ದೇಹ ಇತಿ ಭೇದ ಅಸ್ತಿ, ಮಮ ದೇಹ ಇತ್ಯಪಿ ವದತಿ. ತಥೈವ ಅಹಮಸ್ಮಿ ಕೃಶಃ, ಅಹಂ ಮನುಷ್ಯಃ ಇತ್ಯಾದಿ ಸ್ವರೂಪ ಅಧ್ಯಾಸೋಪಿ ತತ್ರ ಭವತಿ. ಅಹಮಸ್ಮಿ ದೇಹವಾನ್ ಇತಿ ವಕ್ತವ್ಯಂ, ಕಿಂತು ದೇಹೋಸ್ಮಿ ಇತಿ ಏವ ವದತಿ. ಯಥಾ ಮನುಷ್ಯೋಸ್ಮಿ ಇತಿ ವದತಿ ತಸ್ಯ ಕೋ ಅರ್ಥಃ? ದೇಹೋಸ್ಮಿ ಇತ್ಯೇವ ಅರ್ಥಃ. ಮನುಷ್ಯಃ ಕಃ? ಅಯಂ ದೇಹಃ. ದೇಹಸ್ಯ ಆಕಾರ ವಿಶೇಷಃ ಮನುಷ್ಯ ಪ್ರಾಣಿ ತುಲ್ಯಃ. ಮನುಷ್ಯತ್ವ ಅವಚ್ಛಿನ್ನ ಮನುಷ್ಯತ್ವ ಮನುಷ್ಯತ್ವ ವಿಶಿಷ್ಟ ದೇಹಃ ಅಯಂ. ಅತಃವ ಮನುಷ್ಯಃ ಇತಿ ಅಸ್ತಿ. ಗೋತ್ವ ವಿಶಿಷ್ಟ ದೇಹ ಚೇತ್ ಗೌಃ ಭವತಿ. ಏವಮೇವ ಪೂರ್ವಂ ಸಂಬಂಧ ಮಧ್ಯಸ್ಯ ಅನಂತರಂ ಸ್ವರೂಪಾಧ್ಯಾಸೋಪಿ ಕ್ರಿಯತೆ. ತದಾ ಪ್ರಾಯೇಣ ಯತ್ರ ಸಂಬಂಧಾಧ್ಯಾಸಃ ಜಾಯತೆ, ಯದಿ ಸ ಸಂಬಂಧಾಧ್ಯಾಸಃ ಅತೀವ ರೂಢಃ, ಅತ್ಯಂತ ರೂಢಃ ದೃಢಃ ಯದಿ ಭವತಿ ಚೇತ್ ಅನಂತರಂ ಸ್ವರೂಪಾಧ್ಯಾಸೇನ ಪರಿಣಮ್ಯತೆ. ಏವಮೇವ ಭವತಿ. ಯಥಾ ರೋಗಿ ರೋಗಃ ಆಗತಃ, ಪ್ರಯತ್ನಃ ಕೃತಃ ರೋಗಸ್ಯ ನಿವಾರಣಂ ಕರ್ತುಂ. ಪ್ರಯತ್ನೇ ಕೃತೇಪಿ ರೋಗಸ್ಯ ನಾಶಃ ನ ಅಭವತ್. ಕಾಲಾನಂತರಂ ಅಹಂ ರೋಹಿ ಅಸ್ಮಿ ಸ್ವರೂಪ ಅಧ್ಯಾಸ ಕ್ರಿಯತೆ. ರೋಗಿ ಅಹಮೇವ ಅಸ್ಮಿ. ಕಶ್ಚನ ಪೃಚ್ಛತಿ ರೋಗಿ ಕಃ ಇತಿ ಪೃಷ್ಟೇ ಅಹಮಸ್ಮಿ ರೋಗಿ ಇತಿ ವದತಿ. ಕುತಃ? ತತ್ರ ಅಧ್ಯಾಸ ಕೃತಃ. ಪ್ರಥಮಂ ತು ಸಂಬಂಧ ಕೃತ್ವಾ ಸಂಬಂಧಸ್ಯ ನಿವಾರಣ ಯೋಗ್ಯತಾ ಯದಿ ನಾಸ್ತಿ ನಿವಾರಿತಂ ಅಸಮರ್ಥಃ ತದಾಚೇತ್ ಕಾಲಾನಂತರಂ ಪುನಃಪುನಃ ಅಧ್ಯಾಸೇನ ಪುನಃಪುನರ ಅಭ್ಯಾಸೇನ ಸ ದೃಢೀಭವತಿ ರೂಢೀಭವತಿ. ಏವಂ ಚೇತ್ ಪುನಃ ನಿವಾರಣಂ ಅಶಕ್ಯಂ ಭವತಿ. ತತ ಸ್ವರೂಪ ಅಧ್ಯಾಸಃ ತದೇವ ಭವತಿ. ಏವಂ ಸಂಬಂಧೇನ ಸಂಬಂಧಿನಃ ಅಭ್ಯಾಸ ಅಧ್ಯಾಸಃ ಸ್ವರೂಪಶ್ಚ ಅಧ್ಯಸ್ಯತೆ. ಅಹಮೇವ ಸಕಲಃ ವಿಕಲಃ ಇತ್ಯಾದಿಕಂ ಸರ್ವಂ ಏವಂ ಭವತಿ. ತದಪರಂ ಕೇವಲ ಧರ್ಮ ಅಧ್ಯಾಸ ಇತಿ. ಕೇವಲ ಧರ್ಮ ಅಧ್ಯಾಸ, ಕೇವಲ ಧರ್ಮ ಧರ್ಮಸ್ಯೇವ ಅಧ್ಯಾಸ ನಾನ್ಯಸ್ಯ. ಯಥಾ ಇಂದ್ರಿಯ ಧರ್ಮ ಶ್ರವಣ ಅಶ್ರವಣಜತ್ವಾದಿ. ಇಂದ್ರಿಯ ಧರ್ಮಾಃ ಸಂತಿ ಶ್ರವಣ ಅಶ್ರವಣತ್ವಾದಿ. ಯದಿ
श्रूयते इंद्रियधर्मेण, इंद्रियधर्मेण श्रोत्रधर्मेण श्रूयते अहम श्रोता इति अभिमन्यते, अहम श्रोता इति। किंतु श्रवण कस्य इंद्रियस्य भवति, श्रोत्रेन्द्रियस्य धर्मः श्रवणम्, श्रुति ही श्रोत्रेन्द्रियस्य धर्मः, तथापि तस्य श्रोत्रेन्द्रियस्य धर्मं स्वात्मनि अध्यस्यति अहम श्रोता इति वदति। अतः केवल धर्म अध्यास, किंतु अहम श्रोत्रमिति न वदति, अहम श्रोत्रमिति अभिप्रायः न, किंतु श्रोता अहमिति अभिप्रायः। अतः अत्र स्पष्टता नास्ति, अध्यासः अस्ति। एवमेव अध्यासं कृत्वा यदा अध्यासभाष्ये उक्तं मूकः काणः बधिरः इति इन्द्रियधर्मान् आत्मनि अध्यस्यति, मूकः भवति वा काणः भवति अक्ष्णा, मूकः भवति वाच तदा बधिरः भवति श्रुत्या, किन्तु तत्सर्वम् आत्मनि अध्यस्य, धर्माध्यासं कृत्वा, केवल धर्माध्यासं कृत्वा अहमेव अस्मि इति। किन्तु अत्र स्वरूप अध्यासो न भवति इति विशेषः, पूर्व स्वरूप अध्यासः न भवति, पूर्वं तु स्वरूप अध्यासः अपि आसीत्, किन्तु अत्र तु स्वरूप अध्यासः न भवति, केवल सम्बन्धाध्यासे स्वरूप अध्यासः नास्ति, केवल धर्म अध्यासे भी स्वरूप अध्यासः नास्ति, अदेव केवल शब्दः प्रयुक्तः। किंतु संबंधेन संबंधिनः अध्यासे स्वरूप अध्यासो भी भवति, अत्र तो वाग अहम् इति अभिमानः नास्ति, वाग अहम् अस्मि, वाणी अहम् अस्मि इति अध्यासः न, चक्षुरस्मि इति अध्यासः न, श्रोत्रमस्मि इति न कोपि अध्यस्यति। अतः अत्र भेदः, केवल धर्माध्यासः। एतत् सर्वम् अध्यासभाष्ये एव अस्ति, तत्रैव विस्तरेण ज्ञातुं शक्यते। अनन्तरं भवति धर्मेण धर्मि अध्यासः इति, अयं विभागः धर्मेण धर्मि अध्यासः, धर्मद्वारा धर्मिणि अध्यासः कथं भवति, तत्रैव अस्ति अन्धकरणधर्मान् स्वरूपं च अध्यस्यति। अत्र अन्धकरणस्य स्वधर्मान्, भाष्ये उक्तं तथा अन्धकरणधर्मान् कामसङ्कल्पविचिकित्साध्यवसायादीन् इत्युक्तम्। अन्धकरणधर्मान्, अन्धकरणधर्मान् स्वरूपं च अध्यस्यति, स्वरूपं च अध्यस्यति इत्युक्ते अन्धकरणे अस्ति कामः, अन्धकरणे अस्ति क्रोधः, अन्धकरणे अस्ति सङ्कल्पः, अन्धकरणे अस्ति विचिकित्सा संशयः इति, एतत् सर्वम् अन्धकरणे अस्ति। तथापि अहं कामी, अहमिच्छामि इति आत्मनि अध्यासः क्रियते, अन्धकरणधर्मान् विचिकित्सा अध्यादीन् आत्मनि अध्यस्यति अहमिच्छामि। अस्य को अर्थः, इच्छावान् अहमस्मि, किन्तु इच्छावान् कः? इच्छावान् तु अन्धकरण, अन्धकरणं तु इच्छावत्, किन्तु तस्य स्वरूप अध्यासं कृत्वा, अन्धकरणस्य स्वरूप अध्यासं कृत्वा अहम् इच्छावान् इति, इच्छालुरहमस्ति, अहमस्मि इति वदति। अत एव इच्छा अन्धकरणधर्मः, किन्तु अत्र अध्यस्तः, अतः धर्मेण धर्मि अध्यासः, धर्मद्वारा धर्मि अध्यासः। एवं सङ्कल्पः, सङ्कल्पयामि, इच्छामि, सङ्कल्पयामि, विचिकित्सयामि, मम क्रोधः इति, क्रोधि अस्मि इत्यादिकं सर्वम् अध्यस्यति, धर्मेण धर्मि अध्यासः भवति। धर्मी तत्र वास्तविकधर्मिकः अन्धकरणः, अन्धकरणमस्ति धर्मी, इच्छा तु अन्धकरणे एव अस्ति, आत्मनि नास्ति, किन्तु तथापि धर्मेण धर्मि अध्यासं कृत्वा तद् आत्मनि अध्यारोपयति। अनन्तरं भवति अन्यतर अध्यासः इति, अन्यतर अध्यासः, अन्यतर इति परस्पर अध्यासः, तदा अन्यस्य अन्यधर्माध्यासः। यदा अनात्मनि
न आत्मस्वरूपम अध्यस्यते, अनात्मनि आत्मस्वरूपम न अध्यस्यते, किंतु आत्मनि अनात्मस्वरूपम अध्यस्यते। अयं विशेषः अत्र अन्यतर अध्यास इति द्वयोः परस्पर अध्यास न एकस्य अन्यत्र अध्यासः किंतु अन्यस्य अन्य अध्यासः नास्ति। प्रथमस्य द्वितीय अध्यासः द्वितीयस्य प्रथमे अध्यासः नास्ति इति एवं कथं भवति? अनात्मनि न आत्मस्वरूपम् अध्यस्यते। कुत्र? यथा चक्षुरहमिति न अध्यस्यते, चक्षुरहमिति न अध्यस्यते, चक्षोर्भेदम् अध्यस्यते। किन्तु चक्षोर्यधर्मः अंधत्वम् अंधदा तद अंधदाम आत्मनि अध्यस्यति। चक्षुरहमिति अनध्यस्यन्नपि अंधोहमिति अध्यस्यति। इदानीम् अंधः कः? अंधः कः? चक्षुः। चक्षु अंधं भवति किन्तु अत्र आत्मा अंधः इति अध्यस्यति। अतः अनात्मनि आत्मस्वरूपम् अनध्यस्यापि आत्मनि अनात्मस्वरूपम् अध्यस्यति। अयम् अध्यासः का? इसका नाम अन्यतराध्यासः इति, अन्यतराध्यासो नाम एवं भवति। एवम् इतः परं तद् विवरितम्। अन्योन्यध्यासः परस्पर अध्यासः, अन्यतर अध्यासे अध्यासे तु एकस्य अध्यासः द्वितीयस्य न भवति, किन्तु अत्र अन्योन्यध्यासः। अन्योन्यध्यासः कुत्र? यदा तप्तलोहवत्, तप्तलोहे किं भवति? अग्नेः औष्ण्यं लोहे भवति, लोहस्य आकारादिकं अग्निपिण्डरूपेण तत्र भवति। यदा अग्निगोलकम् इति वदामः, अग्नेराकारः गोलाकारः नास्ति, तथापि पिण्डस्य गोलाकारतां दृष्ट्वा अग्नौ अपि गोलाकारतां आरोपयति। इदानीम् अग्निगोलः एवं भवति। अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्माञ्च अध्यासः इति भाष्ये अस्ति। अन्योन्यस्मिन् अन्योन्यात्मकता अध्यासः, अतः एव अन्योन्य अध्यासः इति वदन्ति। अन्योन्यस्मिन् अन्योन्यात्मकताम् अन्योन्यधर्माञ्च अध्यस्य, अत्र एवम् अहं प्रत्ययिनम् अशेषस्वप्रचारसाक्षिणि प्रत्यगात्मनि अध्यस्य, तं च प्रत्यगात्मानं सर्वसाक्षिणं तद्विपर्येण अन्तःकरणादिषु अध्यस्यति। एतत् सर्वं भवति। तत्र कारणं किं? सम्पर्कः एव कारणम्। अतिनिकटसम्पर्कः, अत्यन्त निकटसम्पर्कः, तदा सामान्येन सम्पर्कादेव एवं जायते। यदा पुष्पलौहित्यस्य स्फटिकमणौ सम्पर्कः जातः, तदेव स्फटिकस्य तथैव आकारः लभ्यते। एवमेव अत्रापि परस्पर अन्योन्य अध्यासः सुप्रसिद्धः। तप्तलोहादौ स्फटिकमण मण्यादौ इत्यादिकं सर्वत्र द्रष्टव्यं। तदेव भाष्ये अन्योन्यस्मिन् अन्योन्यात्मकताम् इत्युक्तम्, अस्य नाम अन्योन्य अध्यासः इति। एतत् सर्वम् अन्यसम्बन्धेनापि भवति, पृथक्तया केवलं तस्य विशेषविचारः क्रियते अन्योन्यस्मिन् भवति इति। अयमेव विशेषः अन्योन्य अध्यासः इति। तत्र धर्माध्यासोऽपि भवति, धर्मे अध्यासोऽपि भवति। अनन्तरं प्रातीतिक अध्यासः इति नाम कश्चन, प्रातीतिक अध्यासः, प्रतीतिकाले अध्यासः इति। प्रातीतिक अध्यासः तात्कालिकः भवति, केनापि कारणेन तात्कालिक आगन्तुकदोषजन्यः अध्यासः भवति। प्रातीतिक अध्यासः, अयम् अध्यासः तात्कालिकः भवति, आगन्तुकदोषजन्यः भवति, दोषनिवारणे अध्यासस्यापि निवारणं भवति। अयम् अध्यासः अनादिरनन्दः न, सातिः सान्तः भवति। यत्काले
तत् आगन्तुकदोषः तदेव भवति। शुक्तौ रजदातिः, शुक्तौ रजदादि अध्यासः प्रातीतिक अध्यासः इत्युच्यते। शुक्तौ रजदादि अध्यासः कुतः? तदा दोषेण कश्चन दोषेण प्रतीतिमात्रं तत्र अस्ति, अतैव दोषनिवारणे जाते प्रतीतिरपि गम्यते। सर्पदर्शनं भवति यथा, तत्र यदि प्रकाशः लभ्यते प्रकाशानेन अनन्तरं सर्पदर्शनं न भवेत्। एवमेव प्रतीति तत्र दोषः आसीत् अन्धकारादिकम्, अन्धकारादिदोषेण निद्रादोषेण स्वप्नदर्शनं एतत् सर्वं प्रातीतिक अध्यासः, प्रातीतिक अध्यासः इत्युच्यते। प्रतीतिकाले भवति, तात्कालिकः भवति, न तु अनादिरनन्तः इति। एवं भवति। ततः परं व्यावहारिक अध्यासः इति कश्चन, वेदान्ते विशेषः अन्यतमः अध्यासः व्यावहारिक अध्यासः, व्यवहारकाले प्रयुक्तः, व्यवहार यावत् व्यवहारः तावत् तिष्ठति। तो व्यवहारस्य सम्बन्धेन यः अध्यासः भवति, कार्यकारणसम्बन्धेन अध्यासः भवति, स एव व्यावहारिक अध्यासः इत्युच्यते। कार्याणां कारणेषु कारणज्ञानेऽपि कार्यरूपेण शब्दव्यवहारः, अयं व्यावहारिक अध्यासः। घटं जानीमः, घटः इति पदप्रयोगः, किन्तु घटो नाम पदार्थः अन्यः नास्ति, मृत्तिके एव अस्ति, मृत्तिके एव किल सत्यं, न तु घटो नाम पदार्थः इति जानन्तः अपि जनाः घटं घटमिति व्यवहरन्ति। एवं कार्याणां कारणेषु कार्यकारणसम्बन्धः, एवमेव कार्यस्य कारणे कारणस्य कार्यसम्बन्धः इत्येवं सर्वं भवति व्यावहारिक अध्यासः। अतः व्यवहारे तथैव सत्यं भवति, कारणज्ञानेऽपि कार्यरूपेण शब्दव्यवहारः, कारणे ज्ञातेऽपि शब्दप्रयोगः सर्वसम्मतः तथैव वर्तते, कारणे ज्ञातेऽपि तथैव भवति। अयं विकल्पः इत्यपि उच्यते, शब्दप्रयोगः भवति, तत्र तादृशः सम्बन्धः कोऽपि नास्ति, किन्तु शब्दप्रयोगः तथैव भवति, तत्र कार्यकारणसम्बन्धे तथैव भवति। यत्र अन्यद् दृष्ट्वापि अन्यद् कल्पयामः, व्यवहारे तथा अस्ति। यदा नोट् इति रूप्यका इति अस्ति, 500 रूप्यका इति, एकस्य कागजपत्रस्य नाम 500 रूप्यका इति, तत्र विचित्रारेखाः सन्ति, चित्राणि सन्ति, चिह्नमस्ति, सर्वकाराणां चिह्नमस्ति, देशचिह्नमस्ति, एतत् सर्वमस्ति, किन्तु किं तत् रूप्यका इति, 500 रूप्यका इति तत्र नास्ति, किन्तु तत्र व्यवहारकाले एतत् सर्वं रेखादिकं चिह्नादिकं सर्वं दृष्ट्वा 500 रूप्यका एतत् रूप्यका भवति इति तत्र नोट् मध्ये कागजपत्रमध्ये 15 कल्पयामः, तदा व्यवहारः कुर्मः। व्यवहारे सदोषः नास्ति, तदा तथैव वक्तव्यम्। अतः अयं यावद् व्यावहारिकः, व्यावहारिकः अध्यासः इत्युच्यते। ज्ञातेऽपि तथैव भवति, अज्ञातेऽपि तथैव भवति, अत्र भेदः न जायते। आचार्ये तत्र भाष्ये उक्तं, सर्वे प्रमाणप्रमेयव्यवहाराः लौकिकाः वैदिकाश्च प्रवृत्ताः इति। एते सर्वे प्रमाणप्रमेयव्यवहाराः, एते वैदिकाः व्यवहाराः वा लौकिकाः व्यवहारः वा, व्यावहारिकाध्यासमनुसृत्येव प्रवर्तन्ते। अतः समानः पश्वादिभिः पुरुषाणां प्रमाणप्रमेयव्यवहारः
न तो केवलम अस्माकं मनुष्याणाम अपि तु पशूनाम अपि एवं भवति ते भी एवमेव इच्छन्ति व्यवहारम अनुसरन्ति तेषां तो कल्पितः तेषामेव व्यवहारः यदि गां दृष्ट्वा घासादिकं यदि प्रयच्छन्ति तथा गावः इच्छन्ति तद् स्वीकर्तुम् इच्छन्ति जिगृक्षन्ति च तदेव तेषाम् इच्छा अस्ति व्यवहारविषये तथैव अस्ति यथा घासहस्तं पुरुषं दृष्ट्वा मम अनुकूलः अयं मां दातुमिच्छति दित्सा अस्ति अस्य इदानीम् अहं तद् गृह्णामि इति चिन्तयित्वा तदेव ग्रहीतुं तं पुरुषं प्रति गच्छति एवमेव व्यवहारः तत्र भवति एवमेव दण्डोद्यतकरं पुरुषम् अभिमुखमुपलभ्य तत्रैव भाष्यकारे उक्तं दण्डोद्यतकरं पुरुषम् अभिमुखमुपलभ्य मां हन्तुमयमिच्छति इदानीम् अयं पुरुषः मां हन्तुमिच्छति मां ताडितुमिच्छति इति मत्वा गावः किं कुर्वन्ति धावन्ति ततः भयेन धावन्ति एवमेव व्यवहारे एतत् सर्वं तथैव भवति अतः समानः पश्वादिभिः पुरुषाणां प्रमाणप्रमेय व्यवहारः लौकिकः वैदिकः सर्वे व्यवहारः तत्सामान्यदर्शनात् व्युत्पत्तिमदामपि पुरुषाणां प्रत्यक्षादिव्यवहारः तत्कालः समान इति निश्चीयते एतत् सर्वं व्यावहारिक अध्यासविषये भगवत्पादैरुपपादितम् अनन्तरं भवति आहार्य अध्यासः इति अयम् अध्यासः यस्मिन् विषये अहम् इदानीं चर्चां कुर्मः नामादिषु ब्रह्माध्यासः एते पूर्वोक्ताः सर्वे अध्यासाः आविद्यकाः अविद्याविषयाः अज्ञानकालीनः अध्यासः विवेकेन तु निवार्यते अपि न निवार्यते इति स्थितिः किन्तु आहार्य अध्यासः तथा नास्ति आहार्य अध्यासः वास्तविकः वस्तुतन्त्रः अध्यासः वस्तुतन्त्रः इति न पुरुषतन्त्रोपि अस्ति यदा कर्म उपासनादिसम्बन्धेन अस्ति इति किन्तु विधिविहितः अध्यासः आहार्य अध्यासः इति वदन्ति नामादिषु ब्रह्म अध्यासः मिथ्या अध्यासाः न सन्ति मिथ्या अध्यासः नास्ति एतत् एषः अध्यासः वा यथार्थः विहितः अध्यासः आहार्य अध्यासो नाम शास्त्रविधिना अध्यारोपित अध्यासः अस्य नाम शास्त्रविधिना अध्यारोपित अध्यासः आहार्य अध्यासः इति यथा उपासनादो भवति नाम्नि ब्रह्मदृष्टिः नाम्नि ब्रह्म अध्यासः प्राणे ब्रह्माध्यासः एवम् आकाशादिषु ब्रह्माध्यासः एवं सर्वत्र भवति उपासनार्थं भवति शास्त्रविहितं भवति शास्त्रविधिना अध्यारोपित अध्यासः आहार्य अध्यासः इति ब्रुवन्ति एवं शालग्रामे हरिः शालग्रामे हरिरस्ति इति पूजनं कुर्मः शास्त्रज्ञानपूर्वकम् एतद् भवति अस्य अध्यासस्य विशेषः अयं स्वाभाविकः नास्ति किन्तु शास्त्रविहितः शास्त्रज्ञान अनन्तरमेव अस्य ज्ञानं भवति अतः शास्त्रज्ञानपूर्वकं भवति तद्व्यावृत्त्यर्थं किं वक्तुं शक्यते तद् व्यावृत्ति नास्ति अस्य अध्यासस्य नाशः नास्ति कुतः शास्त्रविहितत्वात् अतः एव भाष्यकारैः अध्यासो मिथ्या इति भवितुं युक्तम् इति मिथ्याध्यासं पृथक्कृत्य वदन्ति एष आहार्य अध्यासः मीमांसादिशास्त्रेषु पुराणेषु इतिहासेषु आगमग्रन्थेषु सर्वत्र प्रसिद्धः एष अध्यासः मिथ्या नास्ति किन्तु अस्माद् भिन्नाः ये अध्यासाः सन्ति
पूर्वोक्ता अध्यासाः विंशत्यधिका अध्यासाः ये सन्ति ते सर्वे किं मिथ्या इति भवितुं युक्तं विशेष विशेष धर्म धर्मी अन्यतर अन्योन्य प्रातिपदिक व्यावहारिक इत्यादि भेदेन सन्ति किन्तु सर्वे एषे सर्वे एते अध्यासाः मिथ्या एव एष अध्यासाः आहार्य अध्यासा मिथ्या इति न इति सूचयितुमेव अध्यासो मिथ्या इति भवितुं युक्तम् इति भाष्यकारैरुक्तं मिथ्या अध्यासाः एते सन्ति इति अस्यैव अध्यासोपासना अध्यासमानाधिकरणम् इत्यादिकम् उच्यते अध्यासमानाधिकरणम् इति व्याप्त्यधिकरणे ब्रह्मसूत्रे तत्रापि निरूपितमस्ति व्याप्त्यधिकरणे अध्यासमानाधिकरणम् इति तत्रापि निरूपितमस्ति अतः अयम् अध्यासः प्रसिद्धः इति इदानीम् एकवारं वदन्तु यत्किञ्चित् लिखितं सर्वं समीचीनमस्ति वा न वा इति उच्चारयन्तु केवलं नामोच्चारणमलम् एकः धर्माध्यासः द्वितीयं ज्ञान अध्यासः तृतीयं प्रत्यक् अध्यासः चतुर्थं पराग् अध्यासः पञ्चमं स्वरूप अध्यासः षष्ठः संसर्ग अथवा सम्बन्ध अध्यासः पञ्चमाध्यासस्य तादात्म्याध्यास इति नाम अपि स्वरूपाध्यासः तादात्म्याध्यासः षष्ठः संसर्ग अध्यासः अथवा सम्बन्ध अध्यासः सप्तमः धर्माध्यासः अथवा गुण विशेष अध्यासः इत्यादि क्रिया अष्टमः क्रियाध्यासः नवमः धर्मीय अध्यासः दशमः संस्कार अध्यासः एकादशः सोपादिक अध्यासः द्वादशः विरूपादिक अध्यासः त्रयोदशः केवल सम्बन्ध अध्यासः चतुर्दशः सम्बन्धेन सम्बन्धिन अध्यासः पञ्चदशः केवल धर्म अध्यासः षोडश अध्यासः धर्मेण धर्मे अध्यासः सप्तदश अन्यतर अध्यासः अष्टादश अन्योन्य अध्यासः नवदश प्रतीक अध्यासः प्रातीतिक अध्यासः प्रातीतिक अध्यासः प्रातीतिक अध्यासः विंशति व्यावहारिक अध्यासः एकोनविंशति आहार्य अध्यासः ॐ पूर्णमतः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ॐ महाराज ये अध्यास पूरा पढ़ के उसका विवेचन करना वो अध्यास वार्षिक से लेकर के अच्छा है।